शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः सप्तदशाध्यायं पठामः। सप्तदशाध्याये एकोनविंशतितमश्लोकः पठितः। अत्र किं तपसः विषये सात्विकं तपः राजसं तपः तामसं तपः इति तपसः त्रैविध्यं तत्र उक्तं खलु। अस्माकं गुणानामनुसारेण एव अस्माकम् आहारः भवति, अस्माकं यज्ञः भवति, अस्माकं तपः अपि भवति। इदानीं दानं दानविषये अपि दानं कस्मै कस्मै दातव्यं, कदा दातव्यं, कथं दातव्यम् इत्येवम् अत्र वर्ण्यते। दानं कस्मात् कारणात् क्रियते? अस्माकं सर्वेषामपि इदं वस्तु मम, धनं मम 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 इति ममत्वभावना वर्तते खलु। ममत्वभावना यदि महती महत्वभावना वर्तते चेत् तत् सा भावना किं प्रत्यर्थिरूपेण भवति। कस्य प्रत्यर्थिरूपेण? साधनमार्गे प्रत्यर्थि इत्युक्ते प्रतिद्वन्द्वी अथवा एनिमि, आब्स्टेकल् रूपेण भवति। साधनमार्गे आब्स्टेकल् रूपेण भवति। अत एव शनैः शनैः ममत्वभावना किञ्चित् शिथिलीकरणीया। ममत्वभावनायाः शिथिलीकरणं तत्र अपेक्षितमस्ति। शनैः शनैः ममत्वभावना शिथिलीकरणीया भवति। अत एव वयं किं कदाचित् दानम् अस्मिन् सन्दर्भे अस्मिन् सन्दर्भे दातव्यम् इति यदि विधिः वर्तते चेत् मनुष्यः ददाति। यदि विधिः न वर्तते चेत् मनुष्यः कदापि न ददाति। यदि देवालय उदाहरणतया वयं तिरुपति इत्यादि तिरुमला इत्यादि क्षेत्रेषु गच्छामः, तत्र हुण्डी दृश्यते। यदि धनं स्थाप्यते चेत् अस्माकं किमपि पुण्यं भवति, उत्तमलोकान् प्राप्नुमः। अथवा यत् अस्माकं या इच्छा वर्तते तस्याः इच्छायाः पूरणं भवति इत्येवम् अस्माकं मनसि भवति। परन्तु केचन जनाः निष्कामभावनया एव केचन जनाः ददति। परन्तु बहवः जनाः निष्कामभावनया न ददति, परन्तु ट्रेड् ट्रेड् रूपेण एव अहम् एतत् दास्यामि, त्वम् एतत् मह्यं यच्छ इति। अहम् एतत् दास्यामि, त्वम् एतत् यच्छ इत्येवम् अस्माकं ट्रेड् रूपेण एव भवति भगवता सह अथवा वेङ्कटेश्वरेण सह। एवम् अस्माकं चिन्तनं भवति। अतः साधनमार्गे एषा भावना साधनमार्गे किं भवति, तत् प्रतिद्वन्द्वी भवति। अत एव दानम् इति निष्कामभावनया दानं करणीयम् इति अत्र विषयः। एवमेव निष्कामभावनया करणीयम्, अनुपकारिणे करणीयम्, यत्र अपेक्षितमस्ति तत्रैव दातव्यम्, यस्मिन् काले अपेक्षितमस्ति तस्मिन् काले एव दातव्यम्, एवमेव यः पात्रः अथवा योग्यः भवति तस्मै एव दातव्यम्, अयोग्याय न दातव्यम् इत्यादि सर्वमपि यत्र वर्ण्यते। प्रथमं सात्विकं दानं कथं वर्तते, अनन्तरं राजसं दानं कथं वर्तते, तामसं दानं कथं वर्तते इति अत्र त्रयः श्लोकाः दानविषये अस्माकं ममत्वभावनायाः शिथिलीकरणार्थं, न्यूनीकरणार्थम् एते श्लोकाः। प्रथमं श्लोकं पठतु श्रीनिवास। प्रथमम् इत्युक्ते 20तमः श्लोकः। तथैव आचार्य। दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। दातव्यम् इति यत् दानं दातव्यम् इति यत् दानं दीयते अनुपकारिणे देशे काले च पात्रे च तत् दानं सात्विकं स्मृतं। सुलभः शब्दः एव। यत् दानं दातव्यम् इति दीयते, यत् दानं दट् विच् इति, यत् दानं दातव्यम् इत्युक्ते
अयं मम विधि इयं मम विधिः अयं मम धर्मः इति अयं मम धर्मः दानम् इदानीं दातव्यम् अयमेव धर्मः इति मनसि कृत्वा इति मनसि निधाय न तु फलापेक्षया अस्मिन् क्षेत्रे किमपि दातव्यम् अस्मिन् प्रदेशे क्षेत्रम् इत्युक्ते न केवलं पुण्यदेशेषु अपि तु यत्र सन्दर्भानुसारेण यत्र आवश्यकं भवति यत्र दातव्यं भवति तत्र अस्मिन् सन्दर्भे मया दातव्यम् इति यदि चिन्तितं चेत् दातव्यम् अत्र किं फलाकाङ्क्षां विना अत्र शङ्कराचार्याः किं लिखन्ति न तु फलाकाङ्क्षां मनसि निधाय फलस्य आकाङ्क्षा न भवति अनेन अहं पुण्यं प्राप्स्यामि इति वा अनेन दानेन अहं महत् दानं करोमि अनेन दानेन मम मरणसमये इन्द्रः मह्यं रथं प्रेषयिष्यति मह्यं रथं वयं कथासु पठामः कदा कदा कथासु पुराणकथासु पठामः इन्द्रः रथं प्रेषयति तस्य रथे अयं महाशयः उपविश्य गच्छति इति अत्र कथाः तत्र पठामः वयम् एवं फलाकाङ्क्षा न भवति फलाकाङ्क्षां विना एव दातव्यमिति कथं दीयते अनुपकारिणे दीयते उपकारी इत्युक्ते कस्मिंश्चित् समये अस्माकम् उपकारं कृतवान् अथवा उपकृतवान् उपकारं करोति अथवा उपकरोति इति खलु कस्मिंश्चित् समये अहं पूर्वकाले कदाचित् मह्यम् उपकारं कृतवान् अथवा इदानीं कुर्वन् अस्ति अथवा आगामिकाले करिष्यति इति शङ्का भविष्यति अथवा अनुपकारिणे इत्युक्ते किं तत्र शङ्कराचार्याणां भाष्यं किं वर्तते अनुपकारिणे प्रत्युपकार असमर्थाय इति ते लिखन्ति प्रत्युपकार असमर्थाय यदि अहं यत्किञ्चित् दास्यामि चेत् आगामिसमये सः किमपि प्रत्युपकारं करिष्यति सामान्यतया कार्यालयेषु एवं भवति सर्वकारकार्यालयेषु गवर्नमेंट आफीसस् सर्वकारकार्यालयेषु एवमेव भवति तूष्णीम् आगत्य किमपि दानं वायनदानं कुर्वन्ति जनाः आगामिसमये कदाचित् उपयोगी भवति अयम् इति उपकारी भवति भविष्यति इति आशया अतः अत्र अत्र अनुपकारिणे दातव्यं न तु कार्यालये दत्वा यदि भवान् ददाति चेत् सः तत् दानं न भवति अनुपकारिणे प्रत्युपकार असमर्थाय समर्थाय अपि निरपेक्षं दीयते यद्यपि सः समर्थः अपि तदापि निरपेक्षम् इत्युक्ते उपकारस्य प्रत्युपकारस्य अपेक्षा न भवति इति इत्येवम् अत्र विषयः फलाकाङ्क्षा न भवत्येव उदाहरणतया वायनदानं कुर्मः वरलक्ष्मीव्रतं वा किमपि अन्यत् व्रतं वर्तते तत्र वायनदानं कस्मै दीयते काचित् बान्धवी वर्तते तस्यै शाटिका दीयते सा अपि आगामिकाले शाटिकां ददाति यदि भवती 10,000 रूप्यकाणि व्ययित्वा शाटिकां ददाति चेत् अन्या अपि सा अपि 10,000 रूप्यकाणि व्ययित्वा शाटिकां दास्यति आगामिकाले इति अस्माकं मनसि भावना वर्तते एवं मास्तु इति एवं बान्धवाः एव परस्परं वायनदानं कुर्वन्ति एवं न करणीयम् इति शास्त्राणि अपि वदन्ति बान्धवाः एव परस्परं वायनदानं कुर्वन्ति चेत् तत् केवलं गेम् एव भवति न तु दानं भवति इति एवम् अनुपकारिणे आगामिकाले प्रत्युपकारं करोति इति भावनया एवम् उपकारी उपकरोति इति उपकारी उपकारिणे इति चतुर्थी विभक्ति न प्लस उपकारिणे अनुपकारिणे उपकारं करोति इति उपकारी अथवा उपकरोति इति उपकारी न उपकरोति इति अनुपकारी अनुपकारिणे इति चतुर्थी विभक्ति एवं दीयते अनुपकारिणे देशे काले च पात्रे च देशे इति शब्दस्य व्याख्यातारः सर्वेपि किं लिखितवन्तः इत्युक्ते पुण्यक्षेत्रेषु इति उदाहरणतया इदानीं मया उक्तं खलु तिरुमलक्षेत्रे काशीक्षेत्रे अयोध्याक्षेत्रे वा रामेश्वरक्षेत्रे वा इत्यादि क्षेत्रेषु यदि दीयते चेत् महत् पुण्यं भवति इति सर्वं गृहे दानं दद्मः चेदपि पुण्यं भवति परन्तु क्षेत्रेषु दीयते चेत् महत् पुण्यं भवति इति शास्त्राणि वदन्ति खलु अत एव
किं कुर्मः क्षेत्रेषु दानं कुर्मः अत एव तथैव काले काले इत्युक्ते किमपि कस्मिंश्चित् पुण्यकाले सङ्क्रान्तिसमये वा अन्यस्मिन् समये किमपि अन्य किमपि अथवा केचित् संस्काराः भवन्ति विवाहसंस्कारः उपनयनसंस्कारः इत्यादि कालेषु संस्कारकालेषु तेषु कालेषु तेषु समयेषु अपि धनं दीयते अथवा वस्त्राणि दीयन्ते एवं अथवा भोजन वितरणम् इत्यादि क्रियते एवं देशे काले च पात्रे च पात्र इत्युक्ते पात्र पात्रम् इति शब्दं वयं जानीमः पात्रं चषकम् एतदपि पात्रमेव जलपात्रं पात्रम् इत्युक्ते पात्र पाति त्रायते इति रक्षति रक्षति इति पाति त्रायते इति पात्रम् इति यत् अन्नं वा जलं वा यत्किञ्चित् तत्र स्थाप्यते तत् अन्नं जलं वा तत् पात्रं रक्षति पात्रं नपुंसकलिङ्गशब्दः अपि वर्तते पात्री इत्यपि वर्तते पात्रः इति पुंलिङ्गशब्दः अपि वर्तते त्रिषु लिङ्गेषु अपि पात्रं पात्र इत्युक्ते अर्थः कः अत्र अस्मिन् सन्दर्भे पात्रम् इत्युक्ते वेसल् इति न पात्रम् इत्युक्ते योग्यः इति विद्यादानाय पात्रः अथवा धनदानाय पात्रः एवं पात्रः इत्युक्ते योग्यः इति एकः श्लोकः अपि वर्तते खलु विद्या ददाति विनयं विनयात् याति पात्रताम् इति विनयात् याति इत्युक्ते गच्छति गच्छति इत्युक्ते प्राप्नोति इति विनयात् विद्या किं ददाति विनयं ददाति विनयेन किं भवति पात्रत्वम् अथवा पात्रतां विनयाद् याति प्राप्नोति पात्रताम् इत्युक्ते सः पात्रः भवति अर्थात् he becomes yogya eligible fit iti eligible suitable fit iti पात्रः इति अत्र पात्रे च देशे काले च पात्रे च कः पात्रः इत्युक्ते व्याख्यानेषु किं लिखन्ति इत्युक्ते कश्चित् पण्डितः वेदपण्डितः सज्जनः इत्यादि इत्यादि जनाः एव तत्र किं काले सङ्क्रान्त्यादौ पात्रे च षडङ्गवित् वेदपारगः इत्यादौ इति शङ्कराचार्याणां भाष्ये वर्तते षडङ्गवित् अयं षडङ्गवित् इत्युक्ते वेदानां षडङ्गानि सः जानाति इति षट् अङ्गानि खलु सन्ति खलु शिक्षा व्याकरणं निरुक्तं ज्योतिषम् इत्यादि षट् अङ्गानि सन्ति खलु तानि अङ्गानि सः जानाति इति षडङ्गवित् वेदवित् इति वत् वेदान् जानाति इति वेदवित् षडङ्गानि जानाति इति षडङ्गवित् इति एवं अन्यश्च अन्यत्र किं पात्रे च इति कीदृशः दीयते विद्या विद्या तपोयुक्ताय इति मधुसूदनसरस्वत्याः व्याख्यायां वर्तते विद्या तपोयुक्ताय युक्ताय इति कीदृशाय अनुपकारिणे इति देशे काले च पात्रे च तत्र चत्वारः अंशाः तत्र उक्ताः प्रथमः अंशः अनुपकारिणे इति अनन्तरं च देशे इति अनन्तरं च काले अनन्तरं च पात्रेषु चत्वारः यदि यदि सर्वेषामपि समुच्चयः भवति चेत् समुच्चयः इत्युक्ते काम्बिनेशन् यदि सर्वेषामपि समुच्चयः अनुपकारी भवतु उत्तमः देशः भवतु उत्तमः कालः भवतु उत्तमः पात्रः भवतु यदि सर्वेषां समुच्चयः अस्ति चेत् महान् गुणः इति यत्र नीलकण्ठव्याख्यायां नीलकण्ठः लिखति उभयसमुच्चये तु महान् गुणः इति भावः देशकाल अनुपकारित्वविशिष्टे दानम् इत्येका कोटिः पात्रे दानम् इति सर्वेषां समुच्चयः इत्युक्ते काम्बिनेशन् उत्तमः भवति उत्तमदेशः भवति उत्तमः कालः भवति अनुपकारी भवति एवं भवति चेत् महान् गुणः इति ते लिखन्ति परन्तु अत्र आधुनिकदृष्ट्या अपि वयं पश्यामः चेत् अत्र प्राचीनव्याख्यासु सर्वत्र पुण्यदेशः पुण्यकालः वेदपण्डितः इत्येवमेव दत्तं परन्तु इत्येवमेव लिखितं परन्तु अस्माभिः एतत् चिन्तनीयं केवलं पुण्यक्षेत्रे एव अथवा पुण्यदेशे एव पुण्यकाले एव अथवा योग्याय एव दातव्यमिति चेत् लोके अनेके जनाः किं भवन्ति दानयोग्यतां न प्राप्नुवन्ति खलु अनेकेषां जनानां दानयोग्यता न भवति कश्चित् रोगी वर्तते कश्चित् रोगी धनं तस्य समीपे धनं नास्ति सः दानाय योग्यः भवति एवमेव देशे देशे इत्युक्ते उदाहरणतया कुत्रचित् एकस्मिन् देशे अनावृष्टिः भवति
तत्र आहारधान्यानि न भवन्ति, आहारधान्यानि न भवन्ति, आहारस्य लोपः वर्तते। तत्र तत्र भोजनदानम् इत्यादिकं करणीयम्। एवमेव यत्र युद्धानि सङ्ग्रामः अथवा युद्धानि भवन्ति खलु, उदाहरणतः इस्रायल् गाजा स्ट्रिप् इति, तत्र किं कुर्वन्ति अमेरिका जनाः, भोजन तत्र भोजनं तत्र ते तत्र सप्लै कुर्वन्ति, प्रेषयन्ति, भोजनं प्रेषयन्ति। तत्रापि दानम् अपेक्षितमस्ति। एवं देशे काले च इत्युक्ते उदाहरणतया कश्चित् विद्यार्थी तत्र परीक्षाशुल्कं दातव्यं भवति, परीक्षासमये शुल्कं दातव्यं भवति, अथवा कुत्रचित् गन्तव्यं भवति, इंटर्व्यू कृते कुत्रचित् गन्तव्यं भवति, तस्मै दातव्यं भवति। काले च पात्रे च यः कश्चित् पात्रः, पात्रः इत्युक्ते पात्रस्य उदाहरणं किं, पात्र इत्युक्ते रोगी, मया इदानीमेव रोगीविषये उक्तं खलु, सः अत्यन्तं पात्रः, अत्यन्तं पात्रः, सः निर्धनः, दरिद्रः, तत्र चिकित्साविषये चिकित्सां कारयितुं धनं नास्ति, तस्मै दातव्यम्। अतः अस्माकं विवेकबुद्धिमपि उपयुज्य तत्र निर्णेतव्यं। न केवलं वेदपण्डिताय, न केवलं पुण्यक्षेत्रे एव दास्यामि, पुण्यकाले एव दास्यामि, वेदपण्डिताय एव दास्यामि इति न चिन्तनीयम्। अपि तु अस्माकं बुद्धिम् उपयुज्य, अस्माकं विवेकबुद्धिम् उपयुज्य यत्र कुत्रचित् अपेक्षितं भवति तत्र दातव्यम् इति अस्माभिः आलोच्य, किञ्चित् आलोच्य निर्णेतव्यः विषयः अयम्। एवं एवमस्ति परन्तु एतत् सर्वमपि निष्कामभावनया करणीयमिति, मह्यं पुनः करिष्यति इति न, निष्कामभावनया एतत् सर्वं करणीयम् इति अत्र विषयः। तादृशं दानं किं, सात्विकं दानं, देशे काले च पात्रे च तत् दानं सात्विकं स्मृतं, सात्विकं दानं भवति इति। अनन्तरं श्लोके राजसं दानं कथं भवति इति अनन्तरश्लोके अस्माकं दानस्य मनस्तत्त्वम् अत्र दृश्यते। दानस्य मनस्तत्त्वं, दानं यदि वयं कुर्मः, यत्र यत्र अपेक्षितं भवति तत्र तत्र दानं कुर्मः चेत् अस्माकं मनसि अपि उत्तमाः संस्काराः निर्मिताः भवन्ति खलु। अस्माकं मनसि, अन्तःकरणे उत्तमाः संस्काराः निर्मिताः भवन्ति, चित्तशुद्ध्यर्थमेव, अस्माकं चित्तशुद्ध्यर्थमेव दानं, न तु अन्येषामपि कश्चित् लाभः भवति, परन्तु अस्माकं चित्तशुद्धिः अपि भवति, ममत्वभावना किञ्चित् न्यूना भवति इति अत्र द सैकालजि आफ् दानम् इति वदामः चेत् एवम् अवगन्तुं शक्नुमः। अनन्तरश्लोकं पठतु श्रीनिवास। एवाचार्य। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्। यत्तु प्रत्युपकारार्थं, यत् तु प्रति प्लस उपकारः प्रत्युपकारः खलु, प्रति प्लस उपकारः, अहम् उपकरोमि, सः अपि मां मह्यं किमपि ददाति, उपकरोति इति, माम् उपकरोति इति वा मह्यम् उपकरोति वा, मह्यम् इत्यपि वक्तुं शक्नुमः। यत् तु प्रत्युपकारार्थम् उपकरोति, अन्यः प्रत्युपकरोति इति, प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः, फलम् उद्दिश्य वा दीयते। यत् इत्युक्ते यत् दानं फलमुद्दिश्य दीयते इति अन्वयः। यत् दानं फलम् उद्दिश्य दीयते, मया स्वर्गः प्राप्तव्यः, मया किमपि अन्यः कश्चित् लाभः प्राप्तव्यः इति मनसि निधाय अहम् अत्र सर्वकारकार्यालये एतत् ददामि चेत् तत् उत्कोचं भवति, तत् दानं न भवति, परन्तु उत्कोचमेव भवति। फलम् उद्दिश्य वा पुनः, फलम् उद्दिश्य मया एतत् फलं प्राप्तव्यम् इति मनसि विचिन्त्य यदि दीयते चेत्, दीयते च परिक्लिष्टं, दीयते च परिक्लिष्टं तत् दानं राजसं स्मृतम्। अत्र क्लिष्टः शब्दः कः इत्युक्ते परिक्लिष्टमित्येव। क्लेशः इति वयं जानीमः खलु, क्लेशः, क्लेशः इत्युक्ते मनसः खेदः, अविद्या अस्मिता रागद्वेष अभिनिवेशः पञ्चक्लेशाः इति पतञ्जलि योगसूत्रं वर्तते। अविद्या अस्मिता, अस्मिता इत्युक्ते अहम् इति भावना, अविद्या अस्मिता राग
विषयेषु रागः द्वेषः केषुचित् विषयेषु वा मनुष्येषु वा द्वेषः अस्मिता अविद्या अविद्या सर्वेषां साधारणमेव अविद्या अस्मिता रागद्वेष अभिनिवेशः अहं मया एतत् निर्णीतमस्ति तदेव तदेव सत्यं नान्यत् इति भावना भवति खलु केषाञ्चित् जनानाम् अभिनिवेशः इत्युक्ते एकस्मिन्नेव विषये तस्य दृष्टिः भवति अन्यत्र न पश्यति इति एवम् अभिनिवेशः एते पञ्चक्लेशाः यत्र क्लेशः भवति मनः क्लिष्टम् इति वदामः क्लिष्टं मनः क्लिष्टम् इत्युक्ते क्लेशयुक्तं क्लिष्टम् इति अत्र क्लेशः कः इत्युक्ते अरे मया धनं दातव्यं मया एतावत् धनं दातव्यं कियत् धनं दातव्यं यदि धनं दीयते चेत् मम समीपे धनं न्यूनं भवति इत्येवं किञ्चित् मनसि पीडा भवति सा पीडा एव अत्र क्लेशः पीडा एव लोभवशात् या मनसि पीडा भवति सा पीडा एव अत्र क्लेशः क्लेशयुक्तं मनः क्लिष्टम् इति परिक्लिष्टम् इत्युक्ते कथं एतावत् धनं दातव्यं व्ययितव्यम् इति मनसि चिन्ता भवति व्याख्यां पश्यामः यत्तु प्रत्युपकारार्थं परिक्लिष्टं च कथं एतावद् व्ययितम् इति पश्चात्तापयुक्तम् अरे महत् धनं व्ययितमस्ति अत्र इति पश्चात्तापयुक्तं पश्चात्तापः इत्युक्ते प्रथमं व्ययं करोति पश्चात् तपति मनसि मनसि एव तपते एवं मनसि एव तापं प्राप्नोति एवं पश्चात्तापयुक्तं यथा भवति एवञ्च यद्दीयते तद्दानं राजसंस्मृतम् इति लोभवशात् अन्तःकरणे क्लेशः भवति तदेव अत्र विषयः स एव अत्र विषयः खेदसंयुक्तम् इति शङ्कराचार्याः लिखन्ति खेदसंयुक्तं खेदः इत्युक्ते किं सारो इत्यपि न खेदः इत्युक्ते सैड्नेस् इति वक्तुं शक्नुमः खेदः अरे एतावत् धनं व्ययितमासीत् व्ययितं जातम् इति मनसि खेदः भवति मनसि खेदः इत्युक्ते दुःखः ओ ऐ एम् लूसिङ्ग् सो मच् आफ् मनी इत्येवं यत्तु प्रत्युपकारार्थं कालान्तरे मह्यं दास्यति इति वा अथवा किं स्वर्गं प्राप्स्यामि इति दृष्ट्या वा एवं प्रत्युपकारार्थं फलम् उद्दिश्यते फलमुद्दिश्य इत्युक्ते यद्यपि देशे दीयते यद्यपि देशे काले पात्रे च अनुपकारिणे दीयते तदपि अत्र स्वीकर्तव्यं पूर्वस्मिन् श्लोके किमुक्तम् अनुपकारिणे इति एकः देशे काले पात्रे च इति चत्वारः अंशाः अत्र उक्ताः खलु चत्वारः अंशाः अपि सन्ति चेदपि अनुपकारिणे दीयते फलं देशे उत्तमदेशे काले पात्रे च दीयते परन्तु फलमुद्दिश्य दीयते अत्र पूर्वस्मिन् श्लोके दातव्यम् इति भावनया अयं मम धर्मः इति पूर्वस्मिन् श्लोके अत्र तद्विलक्षणं यत् तु इत्युक्ते पूर्वोक्ताद् विलक्षणमिति अत्र मया फलं प्राप्तव्यमिति यद्यपि देशे काले पात्रे ददाति यद्यपि अनुपकारिणे ददाति तथापि अत्र फलवाञ्छा वर्तते अतः तत् दानं राजसं भवति इति दीयते च परिक्लिष्टं कदाचित् परिक्लिष्टमपि भवति कदाचित् मनसि क्लेशः अपि भवति तत् दानं राजसंस्मृतं राजसमिति स्मृतम् इत्युक्ते ग्रन्थेषु उक्तमिति स्मृतम् इत्युक्ते ग्रन्थेषु एवम् उक्तं पूर्वाचार्यैः एवम् उक्तमस्ति इति अनन्तरश्लोकं पठतु श्रीनिवास अदेशकाले तथैव आचार्य अदेशकाले यद्दानमपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् अदेशकाले अदेशकाले इत्युक्ते अदेशे अकाले अर्थात् पूर्वश्लोकयोः किमुक्तं पूर्वश्लोकयोः द्वयोः अपि अनुपकारिणे देशे काले पात्रे इति उक्तं खलु अत्र ते विषयाः न भवन्ति ते अंशाः न भवन्ति अत्र अदेशकाले अदेशे अकाले कुत्रचित् अदेशे इत्युक्ते यत्र यस्य धनं प्रभूतं धनं वर्तते यस्य समीपे तस्मै किञ्चित् ददाति
अदेशे अकाले अपात्रे अपात्रे सः अपात्र भवति। कस्मिंश्चित् देशे देशे इत्युक्ते सर्वत्र देशे सर्वत्र सुभिक्षता वर्तते। यत्र सर्वत्र सुभिक्षं वर्तते, देशः सुभिक्षं वर्तते, तत्र यदि दानं दीयते चेत् तत् अदेशे भवति। अथवा अकाले अकाले सिनेमा गच्छति अथवा पब् गन्तुम् इच्छति मनुष्यः कश्चित्, तस्मै धनं दीयते चेत् सः किं करोति? अकाले अकाले एव तत्र दानं भवति। अपात्र अपात्र इत्युक्ते कश्चित् टेररिस्ट् भवति, कश्चित् चोरः भवति, कश्चित् अन्यः भवति, तत्र दीयते चेत् किं भवति? सः अन्य निकृष्टकर्माणि एव करोति, परन्तु उत्तमकर्माणि न करोति। एवं तत्र कस्मै दातव्यं, कदा दातव्यं, कथं दातव्यम् इति ज्ञात्वा दातव्यमिति। अदेशकाले यत् दानम् अपात्रेभ्यः च दीयते, यत् दानम् अदेशकाले अपात्रेभ्यः, देशे काले च पात्रे च इति त्रयाणामपि विपरीतः, त्रयाणामपि विपरीतः अत्र विषयः। विपरीतः इत्युक्ते टोटलि आपोजिट्। अपात्रेभ्यः च दीयते असत्कृतं। दानसमये सामान्यतया सत्कारः भवति। सत्कारः इत्युक्ते काचित् विधिः भवति। विधिः इत्युक्ते पादप्रक्षालनं कृत्वा, यदि उत्तमः जनः अस्माकं गृहं प्रति आगच्छति, कश्चित् वेदपण्डितः इत्यादि, पूर्वस्मिन् काले पादप्रक्षालनम् इत्यादिकम् आसीत्। अस्मिन् समये पादप्रक्षालनं इदानीं न कुर्मः। केचित् जनाः कुर्वन्ति, केचित् जनाः अत्र अत्र न दृष्टवान् अहं, परन्तु अमेरिकायां दृष्टवान्। अमेरिकायाम् अस्माकं देशात् स्वामिनः गच्छन्ति, एतेभ्यः एतेषां स्वामिनां पादप्रक्षालनं तत्र अमेरिकादेशीयाः कुर्वन्ति, परन्तु अत्र अस्मिन् देशे पादप्रक्षालनं मया न कदापि दृष्टम्। एवं पादप्रक्षालनं भवतु, परन्तु आदरेण आदरेण तत्र तत्र कुत्रचित् उत्तमस्थाने उपवेशयित्वा तस्मै दीयते चेत् सत्कृत्य दानं करणीयं। परन्तु अत्र किम् असत्कृतम् इत्युक्ते किमपि न कश्चित् सत्कारः वर्तते, न कश्चित् आदरः वर्तते, टेक् इट् इति रीत्या दत्तं। तत्र सत्कारं विनापि तत्र किं भवति? अन्यः शब्दः अवज्ञातमिति, अवज्ञापूर्वकम्। अवज्ञा इत्युक्ते अनादरः। अवज्ञा इति शब्दः वर्तते खलु। अतिपरिचयाद् अवज्ञा इति किमपि वाक्यं वर्तते। अतिपरिचयात् अवज्ञा, दट् इस् फेमिलियारिटी ब्रीड्स् कंटेम्प्ट् इति आङ्ग्लभाषायां वर्तते खलु। तस्य संस्कृतमूलं किम् इत्युक्ते अतिपरिचयाद् अवज्ञा। सन्ततगमनाद् अनादरो भवति। सन्ततं यदि कस्यचित् गृहं प्रति यदि वयं गच्छामः चेत् अनादरः भवति। प्रथमे दिने आगच्छन्तु इति वदन्ति, अनन्तरदिने अपि आगच्छन्तु इति वदन्ति, अनन्तरं दिने यदि सर्वदा यदि गच्छामः चेत् ओ सः आगतः, सः आगतः, आगच्छतु, सः आगतः आगतः इति चिन्तयन्ति। किञ्चित् कालानन्तरं न कश्चित् पश्यति अपि। एवम् अतिपरिचयात् अवज्ञा। अवज्ञा इत्युक्ते कंटेम्प्ट् इति न, फेमिलियारिटी ब्रीड्स् कंटेम्प्ट् इति यद्यपि कंटेम्प्ट् इति शब्दः वर्तते, अवज्ञा, इग्नोर्, जस्ट् इग्नोर् द फेलो। एवम् इग्नोर् अवज्ञा। अवज्ञातं शङ्कराचार्याः लिखन्ति पात्रपरिभवयुक्तं। परिभवः, परिभवः इत्युक्ते पराभवः। तत्र सम्मानं न कुर्वन्ति। आन् दि अदर् हेण्ड् प्रत्युत, प्रत्युत इत्युक्ते आन् दि अदर् हेण्ड् पराभवं कुर्वन्ति, ए टेक् इट् इति रीत्या ददति। एवम् एवं भवति चेत् परिभवयुक्तम्, अर्थात् इन् इन्सल्टिङ्ग् मेनर् इति, इन् एन् इन्सल्टिङ्ग् मेनर् परिभवयुक्तम्। असत्कृतम् अनादरेण, अनादरेण दत्तम्। अवज्ञातम् इन् एन् इन्सल्टिङ्ग् मेनर् इत्येवं पात्रपरिभवयुक्तमिति। असत्कृतम् अवज्ञातं तत् तत् दानं तामसंस्मृतम् इति। केचन जनाः धनिकाः एवं कुर्वन्ति। आधुनिककाले कश्चित् पुरोहितः, अर्चकः वा गृहं प्रति यदि तेषां गृहं गच्छति चेत् कर्माणि करोति। अत्र धनाढ्यः किं करोति? अस्मिन् काले सर्वत्र वयं पश्यामः, ए पन्तुलु अत्र आगच्छ, तेलुगु भाषायाम् ए पन्तुलु इति वदन्ति। ए पन्तुलु इत्युक्ते रे बापन्, अत्र आगच्छ इति वदन्ति।
एवम् अर्धघण्टा अभ्यन्तरे एव पूजा समापनीया मया अन्यत्र गन्तव्यम् इति तत्र उपविशन्ति अर्धघण्टाभ्यन्तरे एव करणीयम् ए पन्तुलु डू इट् फास्ट् इति इत्यपि वदन्ति एवम् अनादरेण अनादरेण यज्ञयागादिकं कुर्वन्ति अनादरेण धनमपि ददति एवं भवति चेत् तत् दानं तामसं तमोगुणयुक्तं तमोगुणयुक्तं दानं भवति इति अत्र विषयः असत्कृतम् अवज्ञातं तत् तामसमुदाहृतं दानस्य फलमपि न भवति पूर्वश्लोकयोः तत्र दानफलं भवति दानफलम् इत्युक्ते प्रथम सात्विकदानस्य यद्यपि सः फलं न इच्छति तथापि फलं भवति अन्यत्र यदा फलम् इच्छति तदा फलं भवति इति न वक्तव्यं कुतः इत्युक्ते यदि कर्मयोगदृष्ट्या करोति चेत् कर्मफलं न भवति खलु द्वितीयश्लोके राजस राजसदाने फलं भवति अत्र तामसदाने फलं न भवति प्रायः प्रत्यवायः भवति प्रत्यवायः इत्युक्ते नेगेटिव् रिसल्ट् प्रायः नेगेटिव् रिसल्ट् अपि भवति इति कुत्रचित् शास्त्रे वर्तते वा मया द्रष्टव्यं प्रायः प्रत्यवायः एव भवति अथवा प्रत्यवायः यद्यपि न भवति तथापि फलं न भवति इति तत् निर्दिष्टमेव फलम् अवश्यं न भवति इति असत्कृतम् अवज्ञातं तत् तामसमुदाहृतं तत्र भाषा तत्र व्याख्यायां किमस्ति पश्यामः अदेशकाले तत्र पापहेतौ अशुचिस्थाने अकाले पुण्यहेतुत्वेन ओके अपात्रेभ्यश्च विद्या तपोरहितेभ्यः नटविटादिभ्यः इति मधुसूदनसरस्वती लिखन्ति शङ्कराचार्याः लिखन्ति मूर्ख तस्करादिभ्यः कश्चित् मूर्खः कश्चित् तस्करः तस्करः इत्युक्ते तीप् इत्येवं तस्करादिभ्यः एवं अपात्रे विद्या तपोरहितेभ्यः नटविटादिभ्यः यद्दानं दीयते किम् असत्कृतम् इत्युक्ते किं प्रियभाषण पादप्रक्षालन पूजादि सत्कारशून्यं प्रियभाषणम् इत्युक्ते इन् अ प्लेजेंट वे इन् अ प्लेजेंट मैनर प्रियभाषणम् इत्युक्ते अस्माकं वाङ्मयं तपः इति पूर्वम् उक्तं खलु वाङ्मयं तपः अत्र स्वीकरणीयं प्रियभाषणं पादप्रक्षालन पूजादि सत्कारशून्यं किमपि सत्कार न कश्चित् सत्कारः भवति तूष्णीं तस्मै किमपि दीयते एवं भवति चेत् तत् दानं तामसं दानं भवति इति अत्र विषयः अत्र दानविषये त्रयः श्लोकाः अस्माभिः इदानीं पठिताः अनन्तरम् ओम तत्सत् इति सर्वेषां कर्मणाम् अस्माकं सर्वेषां कर्मणां सर्वेषु कर्मसु प्रायः कुत्रचित् न्यूनता भवति कुत्रचित् वैगुण्यम् इत्युक्ते किमपि गुणराहित्यम् अथवा गुणराहित्यं कुत्रचित् स्यात् तन्निवारणार्थं वा तन्निवारण साद्गुण्यप्रापणार्थम् इत्युक्ते यद्यपि कश्चित् दोषः वर्तते दोषस्य अपाकरणार्थं किं करणीयम् इत्युक्ते ओम् इति ओम् तत्सत् इति शब्दानां प्रयोगः क्रियते खलु तेषां विषये अनन्तरश्लोकेषु वर्तते आगामि कक्षायां वयं पश्यामः अत्र कश्चित् प्रश्नः वर्तते वा धन्यवादः आचार्य प्रश्नाः न सन्ति आचार्य तर्हि अत्र विरमामः हरिः ओम् तत्सत्